ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्ये नमः। ॐ नमः शिवाय। ॐ ॐ ॐ श्रीगुरुभ्यो नमः। वगिलचर्ल वेणुगोपाल दत्तात्रेय नमः। ॐ द्रां दत्तात्रेय। ॐ श्रीमात्रे नमः। श्री जगद्धात्री स्तोत्रम्। आधारभूते चाधेये धृतिरूपे दुरन्धरे ध्रुवे ध्रुवपदे धीरे जगद्धात्री नमोऽस्तु ते। शवाकारे शक्तिरूपे शक्तिस्ते शक्तिविग्रहे शाक्त्या शास्त्राचारप्रिये देवी जगद्धात्री नमोऽस्तु ते। जयदे जगदानन्दे जगदेकप्रपूजिते जय सर्वगते दुर्गे जगद्धात्री नमोऽस्तु ते। सूक्ष्मातिसूक्ष्मरूपे च प्राणापानादिरूपिणी भावाभावस्वरूपे च जगद्धात्री नमोऽस्तु ते। कालादिरूपे कालेशे कालाकालविभेदिनी सर्वस्वरूपे सर्वज्ञे जगद्धात्री नमोऽस्तु ते। महाविघ्ने महोत्साहे महामाये वरप्रदे प्रपञ्चसारे साध्वीशे जगद्धात्री नमोऽस्तु ते। अगम्ये जगतामाद्ये माहेश्वरि वराङ्गने अशेषरूपे रूपस्ते जगद्धात्री नमोऽस्तु ते। द्विसप्तकोटिमन्त्राणां शक्तिरूपे सनातनी सर्वशक्तिस्वरूपे च जगद्धात्री नमोऽस्तु ते। तीर्थयज्ञतपोदानयोगसारे जगन्मयी त्वमेव सर्वं सर्वस्ते जगद्धात्री नमोऽस्तु ते। दयारूपे दयादृष्टे दयाद्रे दुःखमोचनी सर्वापत्तारिके दुर्गे जगद्धात्री नमोऽस्तु ते। अगम्यधामधामस्ते महायोगीश हृत्पुरे अमेयभावकूटस्थे जगद्धात्री नमोऽस्तु ते इति जगद्धात्री स्तोत्रं सम्पूर्णम्। ॐ जगद्धात्री देव्यै नमः। ॐ दुर्गादेव्यै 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 नमः। श्री गौरी दशकम्। ॐ लीलालब्धस्थापितलुप्ताखिललोकां लोकातीतैर्योगिविरन्तस्थिरमृग्यां लीलालब्धस्थापितलुप्ताखिललोकां लोकातीतैर्योगिभिरन्तस्थिरमृग्यां बालादित्यश्रेणिसमानद्युतिपुञ्जां गौरीमम्बामं गुरुहाक्षीमगमीडे प्रत्याहाराध्यानसमाधिस्थितिभाजां नित्यं चित्ते निर्वृतिकाष्ठां कलयन्ति सत्यज्ञानानन्दमयीं तां तनुरूपां गौरीमम्बामं गुरुहाक्षीमगमीडे चन्द्रापीडानन्दितमन्दस्मितवक्त्रां चन्द्रापीडालङ्कृतनीलालकभाराम् इन्द्रोपेद्यार्यक्षितपादाम्बुजयुग्मां गौरीमम्बामं गुरुहाक्षीमहमीडे आदिक्षान्तामक्षरमूर्चा विलसन्ति भूते भूते भूतकदम्बा प्रसवित्रीं शब्दब्रह्मानन्दमयीं तां तटिदाभां गौरीमम्बामं गुरुहाक्षीमहमीडे मूलाधारादुत्थितविद्याविधिरन्ध्रं। सौरं चान्द्रं व्याप्य विहारज्वलिताङ्गी येयं सूक्ष्मात् सूक्ष्मतनुस्तां सुखरूपां गौरीमम्बामम्बुराची वहनीडे नित्यशुद्धो निष्कल एको जगदीशः साक्षी यस्या सर्गविधौ संहरणे च विश्वत्राणक्रीडनलोलां शिवपत्नीं गौरीमम्बामम्बुरुहाचीमहमीडे यस्या कुक्षौ लीनमखण्डं जगदण्डं भूयो भूय प्रादुरभूदुत्थितमेव पत्या सार्धं तां रजताद्रौ विहरन्ती गौरीमम्बामम्बुरुहाचीमहमीडे यस्या मोदं प्रोतमशेषं मणिमाला सूत्रे यद्वत्कापि चरं चाप्यचरं च सामध्यात्मा ज्ञानपदव्यागमनीया गौरीमम्बामम्बुरुहाचीमहमीडे नानाकारैः शक्तिकदम्बैर्भुवनानि व्याप्य स्वैरं क्रीडति येयं स्वयमेका कल्याणीं तां गौकल्पलतामानति भाजां गौरीमम्बामम्बुरुहाचीमहमीडे आजापाशक्लेशविनाशं विदधानां पादाम्भोजध्यानपराणां पुरुषाणाम् ईशामीशार्दाङ्गहरां तामभिरामां गौरीमम्बामम्बुरुहाचीमहमीडे प्रातःकाले भावविशुद्धप्रणिधानाद्भक्त्या नित्यं जल्पति गौरी दशकं जघा वाचां सिद्धिं पदमग्र्यां शिवभक्तिं तस्यावश्यं पर्वतपुत्री विदधाति इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः गौरी दशकं सम्पूर्णं। लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु। ओम शांति शांति शांति। स्वस्ति।